दशमस्कन्धः अथ त्रिचत्वारिंशोऽध्यायः 43rd chapter रागम् आरभि। श्रीशुक उवाच अथ कृष्णश्च रामश्च कृतशौचौ परन्तप मल्लदुन्दुभिर्घोषं श्रुत्वा द्रष्टुमुपेयतुः रङ्गद्वारं समासाद्य तस्मिन्नागमवस्थितम् अपश्यत् कुवलया पीठं कृष्णः अम्बष्टः प्रचोदितम् बद्ध्वा परिकरं शौरिः समुख्य कुटिलालकान् उवाच हस्तिपं वाचा मेघनादगभीरया अम्बष्टाम्बष्टमार्गं नो देहि अपक्रममाचिरं नो चेत् सकुञ्जरं त्वाद्य नयामि यमसादनम् एवं निर्बत्सितोऽम्बष्टः कुपितः कोपितं गजं चोदयामास कृष्णाय कालान्तकयमोपमम् करीन्द्रः तम् अभिद्रुत्य करेण तरसा गृहीत कराब्धिगलितः सोमुं निहत्याङ्ग्रिष्वलीयत संक्रुद्धः तम् चक्षाणः ग्राणदृष्टिः स केशवम् परामृशत् पुष्करेण सप्रसख्य विनिर्गतः पुच्छो प्रगृह्य अतिबलं धनुषः पञ्चविंशतिं विचकृष्यता नागं सुपर्ण इव लीलया सपर्यावर्तमानेन सव्यदक्षिणतोच्युतः बभ्रामभ्राम्यमानेन गोवत्सेनेव बालकः ततोऽभिमुखमभ्येत्य पाणिना हत्यवारणम् भ्राद्रवन् पातयामास स्पृश्यमानः पदे पदे तधावन् क्रीडया भूमौ पतित्वा सहस उत्थितः तम् मत्वा पतितं क्रुद्धः दन्ताभ्यां सोहनच्छितिम् स्वविक्रमे प्रतिगते कुञ्जरेन्द्रोऽत्यवर्षितः चोद्यमानो महामात्रैः कृष्णम् अभ्यद्रवदृशा तमापतन्तमासाद्य भगवान् मधुसूदनः निगृह्य पाणिना हस्तं पातयामास भूतले पतितस्य पदाक्रम्य मृगेन्द्र इव लीलया दन्तमुत्पाट्य तेनैवम् अस्तिपांश्चाहनद्दरिगे पृथकं द्विपमुत्सृज्य दन्तपाणिः समाविशत् हंसन्यस्तविषाणोऽसृग मदबिन्दुभिरङ्कितः विरूढस्वेदकनिका वदनो गुरुगो बभो पृथो गोपैः कतिपयैः बलदेव जनार्दनो रङ्गं विविशतु राजन् गजदन्तवरायुधो मल्लानाम् अशनिः नृणां नरवरः स्त्रीणां स्मरो मूर्तिमान् गोपानां स्वजनः असतां क्षितिभुजां शास्ता स्वपित्रो शिशुः मृत्युः भोजपते विराड विदुषां तत्त्वं परं योगिनां वृष्टीना परदेवतेति विदितो रङ्गं गतः साग्रजः हतं कुवलया पीडं दृष्ट्वा तावति दुर्जयो कंसो मनस्पति तदा वृषम् उद्विविजे नृप तौ रेजतु रङ्गगतौ महाभुजौ विचित्रवेषाभरणस्रगम्बरौ यथा नटौ उत्तमवेषधारिणौ मनक्षिपन्तौ प्रभया निरीक्ष्यता उत्तमपूरुषौ जना मञ्जस्थिता नागरराष्ट्रका प्रहर्षवेग उत्कलित ईक्षणाननाः पपूर्णतृप्ता नयनैः तदाननं पिबन्तैव चक्षुर्भ्यां लिखन्तैव जिह्वया जिघ्रन्तैव नासाभ्यां सृष्यन्तैव बाहुभिः ऊचुः परस्परं ते वै यथा दृष्टं यथा श्रुतं तद्रूपगुणमाधुर्य प्रागल्भ्यस्मारिता इव एतो भगवतः साक्षादरेः नारायणस्य हि अवतीर्णा विकांशेन वसुदेवस्य वेश्मनि एष वै किल देवक्यां जातो नीतश्च गोकुलम् कालमेतं वसन् गूढो ववृदे नन्दवेश्मनि पूतनानेन नीतान्तं चक्रवातश्च दानवः अर्जुनो गुह्यकेशीदेनुकोऽन्ये च तद्विदाः गावः सपाला एतेन दावाग्नेः परिमोचिताः कालियोदमितः सर्प इन्द्रश्च विमदकृतः सप्ताहमेक अस्तेन दृतोद्रिप्रवरूमुना वर्षवाताशनभ्यश्च परित्रातं च गोकुलम् गोप्योऽस नित्यमुदित हसितः प्रेक्षणं मुखम् पश्यन्तो विविधान्तापान् तरन्ति स्म आश्रमं मुदा वदन्ति अनेन संवंशोऽयं यदोऽसु बहुविश्रुतः श्रियं मिशो महत्त्वं च अत्स्यसे परिरक्षितः अयं शास्याग्रजः श्रीमान् रामः कमललोचनः प्रणम्बो निगतो येन वत्सको एव कादयः जनेष्वेवं ब्रुवाणेषु तूर्येषु निनदत्सु च कृष्णरामो समाभाष्य चाणूरो वाक्यमब्रवीत् हे नन्दसूनो हे राम भवन्तु वीरसम्मतौ नियुद्धकुशलौ श्रुत्वा राज्ञाहूतो दिदिक्षुणा
प्रियं राज्ञः प्रकुर्वन्त्यः श्रेयो विन्दन्ति वै प्रजाः मनसा कर्मणा वाचा विपरीतं मतोऽन्यथा नित्यं प्रमुदिता गोपा वत्सपाला यथा स्फुटं वनेषु मल्लयुद्धेन क्रीडन्तः चारयन्ति गागा तस्माद् राज्ञः प्रियं यूयं वयं च करवामहे भूतानि नः प्रसीदन्ति सर्वभूतमयो नृपः तन्निशम्य अब्रवीत् कृष्णः देशकाल उचितं वचः नियुद्धमात्मनोऽभीष्टं मन्यमानोऽभिनन्द्य च प्रजाभोजपतेरस्य वयं चापि वनेचराः करवाम प्रियं नित्यं तन्नः परमनुग्रहः बाला वयं तुल्यबलैः क्रीडिष्यामो यथोचितं भवेन्युद्धं मा धर्मः स्पृशेन्मल्ल सभासदः चाणूरौ उवाच न बलो न किशोरस्त्वं बलश्च बलिनां वरः लीलय इभो हतो येन सहस्रद्विपसत्त्वभृत् तस्माद् भवद्भ्यां बलिभिः योद्धव्यं न अनयोत्र वे मयि विक्रमवार्ष्णेय बलेन सह मुष्टिकः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कुवलयापीडवधो नाम 43 श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।